ओम मणित्रयं नमस्कृत्य वृत्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 22तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे अस्माभिः तावत् तत्र वृत्रघ्नाः इत्यादिषु अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा भवति इति न्यायस्य उपस्थित्या तत्र हन्तेरत्पूर्वस्य इत्यत्र योगविभागानन्तरम् अत्पूर्वस्य इत्यनेन सूत्रेण हन्तेः इति अव्यवहितस्य अर्थात् अनन्तरतः विद्यमानस्य एव सूत्रस्य बाधः स्यात् न तु ततः अपि प्राक्तनानां विधीनां बाधः स्यात् इति या अनिष्टता प्राप्यमाणा भवति तस्याः अनिष्टतायाः निवृत्तिः तत्र योगविभागसामर्थ्यात् कृता। योगविभागसामर्थ्यात् एकादुत्तरपदेणः इति णत्वमपि अत्र निवर्तते इति पठितं। ततश्च नकारे परे कुत्वविधिसामर्थ्यात् अल्लोपः न स्थानिवत्। अतः वृत्रघ्नः इत्यादीनि रूपाणि तत्र सिद्धानि भवन्ति। नाम कुत्वविधानसामर्थ्यात् अत्र स्थानिवद्भावः अल्लोपः स्थानिवद्भावं न प्राप्नोति इति च कश्चन विशेषः तत्र पठितः। ततः माधवमतखण्डनं तत्र विहितं। नाम यत्तु वृत्रघ्नः इत्यादौ वैकल्पिकं णत्वं माधवेन उक्तं तद्भाष्यवार्तिकविरुद्धं। कथं भाष्ये तत्र विरोधो भवति, नाम माधवस्य सिद्धान्तः कथं भाष्यविरुद्धः वर्तते इत्येतस्मिन् विषये अस्माभिः तत्र व्याख्यात्रा भाष्यस्य उद्धृतः भागः पठितः। यथामति च अवगन्तुं यत्नो विहितः। ततः शारङ्गिन् यशस्विन् अर्यमन् पूषन् इति इन्हन् पूषार्यमणांशौ इत्यतः शौच इत्यत्र लब्धाः इन्हन् पूषार्यमाणः पूषार्यमन् एते च अन्येपि ये शब्दाः तेषामपि एकमेकम् उदाहरणम् इतोपि दृष्टम्। इन्नन्तस्य तु उदाहरणद्वयमेव तत्र दृष्टम् अस्माभिः। शारङ्गी यशस्वी अर्यमा पूषा इत्यादीनि उदाहरणानि क्रमशः तत्र दृष्टानि। तत्र यशस्विन् इति विन् प्रत्यये इनः अनर्थकत्वे अपि इन्हन् पूषार्यमणांशौ इति ग्रहणं भवत्येव इत्युक्तम्। ग्रहणं विना वचनं न भवति। अतः तद्ग्राहकं वचनं तत्र अस्माभिः पठितम्। अनिनस्मन् ग्रहणान्यर्थवता च अनर्थकेन च तदन्तविधिं प्रयोजयन्ति इति परिभाषा अस्माभिः सविस्तरं तत्र पठिता। तत्र तस्याः परिभाषायाः अन् इन् अस्मन् इति मुख्यविषयचतुष्टयसम्बद्धाः प्रयोगाः अपि व्याख्यायां दृष्टाः। यथा राज्ञः दाम्नः, शारङ्गी यशस्वी, सुपयाः सुस्रोताः, सुशर्मा सुप्रथिमा इत्यादीनि। ततः अर्यमन् पूषन् इत्येतस्यापि रूपाणि सर्वाणि दृष्टानि। सप्तमीविभक्तेः एकवचने तु विशेषः भवति न विभाषा ज्ञीष्योः इति प्रवर्तते इति अपि तत्र अस्माभिः युगपत् नाम मूले एव तद् चर्चितं दृष्टम्। ततः गतपाठस्य अन्त्यव्याख्यायाः पङ्क्तयः इत्थं पठिताः। मनः इति नङीप् अर्यमन् शब्दे
भूषण शब्दे च अल्लोपे विशेष इत्याह अर्यम्णि इत्यादि विभाषानिस्योः इत्यल्लोपविकल्पः शसादावचितु नित्यमल्लोपः उक्तप्राय इति भावः इति तत्र एतावान् भागः अस्माभिः हलन्तपुल्लिङ्गप्रकरणस्य अस्य तत्र 22तमे पाठे पठितः। अधुना तावत् हलन्तपुल्लिङ्गप्रकरणस्य अस्य अस्माकं क्रमे तत्र 23तमः पाठः अथवा 23 पाठः भवति आरब्धः। तत्र उच्यते नाम अग्रे विशिष्टा काचित् अन्यापि व्यवस्था पठनीया वर्तते, तद्विषये व्याख्याता अधुना कथयन्नस्ति। मह्यते पूज्यते इत्यर्थे कनि प्रत्ययः अयं प्रत्ययः तत्र औणादिकसूत्रमेकं भवति, तेन सूत्रेण विधीयते। श्वन्नुक्षन् पूषन् प्लीहन् मातरिश्वन् मघवन् इत्यादि एकं सूत्रं वर्तते। तद्विषये अग्रे चर्चा भविष्यति। मूले एव तत् सूत्रम् अत्र वक्ष्यते अचिरेण एव। कथयति मह्यते पूज्यते इति इत्यर्थे कनि प्रत्ययः। कस्मात् मह पूजायाम् इति धातुः भवति एकः, तस्मात् धातोः इकारः उच्चारणार्थः। कनि इत्यत्र यः इकारः वर्तते सः उच्चारणार्थः। कः अवशिष्यते? कन् इत्येव अवशिष्यते। ककारः इत्, तस्मिन् प्रत्यये ककारः इति संज्ञकः वर्तते। अन् इति प्रत्ययः शिष्यते। कनि इत्यस्य आहत्य अन् इति अवशिष्यते, अन्यत्तु सर्वं लुप्यते। अनुबन्धः गच्छति। उच्चारणार्थकस्य वर्णस्य तु ग्रहणं न भवति, तत्तु उच्चारणाय एव केवलं भवति इति अपि वयं जानीमः। समीचीनं। कथयति धातोः उगागमः। न एतावता का स्थितिः लब्धा? मह अन् एवं खलु। धातोः उगागमः, धातुः यः वर्तते तस्य उगागमः भवति। कित्वात् सः अन्तावयवः भवति। एवं किल। मह व धातोः अवुगागमः। उगागमः इति न, अवुगागमः। मया धातोः उगागमः इत्युक्तं न न न, अवुक् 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 तस्य अवु अवशिष्यते। किम् अवशिष्यते? अवु। तदेव कथयनस्ति। अवुकी ककारः इति नाम तत्र ककारः इति नाम तत्र क्व अवुक् इति यः आगमः विधीयते। कस्य? धातोः उक्तः। धातुः कः? मह हकारान्तः। एवं खलु। का स्थितिः जायते तर्हि? मह अवु अन्। उकारः उच्चारणार्थः, नाम अवुक् इत्यत्र उकारः यः वर्तते सः उच्चारणार्थः वर्तते। अत एव अव इति अवशिष्यते खलु। कित्वात् अन्तावयवः, अर्थात् आद्यन्तौ टकितौ इति प्रवर्तते। अग्रे उच्यते महधातोश्च हस्य घश्च इति त्रयन्निपात्यते। महधातुः यः वर्तते तस्य यः हकारः वर्तते तस्य हकारस्य घकारादेशः अपि निपात्यते। इदं सर्वम् औणादिकेन सूत्रेण क्रियते कार्यम्। कन् प्रत्ययः, अवुगागमः एवं किल। ततः हकारस्य घकारादेशः, एतत्त्रयं निपात्यते। केन? तदेव कथयति अग्रे। श्वन्नुक्षन् पूषन् प्लीहन् क्लेदन् स्नेहन् मूर्धन् मज्जयन् अर्यमन् विश्वपन्
विश्वप्सन् परिज्मन् मातरिश्वन् मघवन् इति उणादिसूत्रं वर्तते। इति उणादिसूत्रेण निष्पन्ने तस्मिन् मघवन् शब्दे विशेषणाः। पश्यन्तु, इदम् उणादिषु पठ्यते इदं सूत्रं, तत्र अन्ते भवन्तः पश्यन्तः स्युः मघवन् इति वर्तते। साक्षात् निपातितः अयं शब्दः मघवन् इति, परन्तु किं किं निपातितम् अत्र तद् बोध्यमानं वर्तते। तर्हि विषयत्रयम् अत्र निपातितं। कनिप्रत्ययः, धातोः औगागमः, धातोः हकारस्य च घकारः। अतः मघ औ अन् मघवन् इति शब्दः सिद्धः भवति। तस्मिन् शब्दे अस्ति कश्चन विशेषः, तं विशेषम् आह तं विशेषं कथयति इति भावः। तदर्थं सूत्रं वर्तते अग्रे, मघवा बहुलम् इति। मघवन् शब्दविषये अपि महती काचित् व्यवस्था अस्माभिः पठनीया वर्तते। अतः प्रकृते क्रमशः सर्वोऽपि विषयः अस्माभिः यत्नेन जागरूकतया ऐकाग्र्येण च बुद्धौ अवधारणीयः। मघवा बहुलं प्रकृते सूत्रे द्वे पदे स्तः। मघवा इति प्रथमान्तं, मघवन् इत्यस्य प्रथमान्तं मघवा, बहुलम् इति अपि प्रथमान्तमेव पदं भवति। अस्य शब्दस्य व्याख्यानसन्दर्भे एव अग्रे बहुलं नाम किम् इत्यपि वक्ष्यते। यद्यपि अस्माभिः तत्र प्रसङ्गानुरोधेन बहुलार्थः तदा तदा उक्तः, चतुर्धा, क्वचित् प्रवृत्तिः, क्वचिदप्रवृत्तिः, क्वचित् विभाषा, क्वचिदन्यदेव। व्याख्यात्र व्याख्यास्यते, नाम बहुलं नाम किं, भाष्यादिषु बहुलस्य किं स्वरूपमुक्तं वर्तते, तस्य व्याख्यानं करिष्यते। आम्, तर्हि प्रकृतसूत्रेण किं क्रियते, तदर्थमस्य सूत्रार्थः खलु द्रष्टव्यः। सूत्रार्थः कः कथं च लभ्यते इत्येतन्निमित्तं तत्र किं किम् अनुवर्तते इति किल द्रष्टव्यम्। इति चेत् कथयति, अर्वणस्रसौ इत्यतः तृ इत्यनुवर्तते। एकं सूत्रं वर्तते, अर्वणस्रसावनयः इति। तस्मात् सूत्रात् तृ इत्यस्य अनुवर्तनं भवति। तच्च लुप्तप्रथमाकं, तृ इति लुप्तप्रथमाकं भवति। मघवेति तु षष्ठ्यर्थे प्रथमा, नाम मघवा इति प्रथमा उक्ता खलु, सा प्रथमा षष्ठ्यर्थे भवति। तन्नाम तत्र व्यत्ययेन कदाचित् काचित् विभक्तिः विभक्त्यन्तरार्थे भवति। अग्रे ज्ञास्यते तदपि। व्यत्ययो बहुलम् इति सूत्रमेव एकम् अग्रे आगमिष्यति। अतः प्रकृते अत्र या प्रथमा प्रयुक्ता वर्तते सा षष्ठ्यर्थे वर्तते। षष्ठ्याः यः अर्थः कश्चन अस्माभिः पठितः ज्ञातः, सः अर्थः अत्र प्रथमेन मघवा इति पदेन अस्माकं कृते लब्धो भविष्यति इति भावः। मघवन् शब्दस्य इति कश्चन अर्थः लप्स्यते। तदाह व्याख्याता इङ्गितं करोति, मघवन् शब्दस्य इत्यादिना ऋ इति। आदौ सूत्रार्थमेव पश्यामः, मूले पश्यामः। मघवन् शब्दस्य वा तृ
इत्यन्तादेशः स्यात्। मघवन् इति शब्दः यः वर्तते तस्य विकल्पेन तृ इति आदेशो भवति। नाम तर्हि अस्माभिः अत्र मघवन् शब्दस्य अन्त्यः यः वर्तते नकारः तस्य स्थाने तृ आदेशपक्षे अर्थात् त्रादेशपक्षे रूपाणि द्रष्टव्यानि वर्तन्ते। त्रादेशाभावपक्षे अपि रूपाणि द्रष्टव्यानि वर्तन्ते। द्वैविध्यं रूपेषु अत्र द्रष्टुम् अस्माकं सविधे उपलप्स्यते। एवं किल? वा इति अर्थः कुतः आगतः इति जिज्ञासा स्यात् अस्माकं मनसि इति चेत् बहुलग्रहणसामर्थ्यात् आगतः। यतः बहुल इत्यस्य एकः अर्थः विभाषा, बहुलम् इत्यस्य एकः अर्थः विभाषा इत्यपि भवति। क्वचित् प्रवृत्तिः इति एकः अर्थः, क्वचिदप्रवृत्तिः इति द्वितीयः अर्थः, क्वचिद् विभाषा अर्थात् विकल्पेन, क्वचिदन्यदेव, क्वचिदेतत्त्रयं किमपि अन्यदेव भवति, यद् अस्माभिः चिन्तितमपि न भवति, तद् लक्ष्यानुरोधेन भवति इति संक्षेपेण बहुलार्थः उक्तः। व्याख्यायां वक्ष्यते अग्रे। अस्तु, ततः ऋ इति मूले उक्तं खलु ऋ इति नाम तृ इति यः मघवन् शब्दस्य अन्तादेशः उच्यमानः वर्तते। प्रथमार्थे षष्ठ्या अयमर्थः लब्धः अन्त्यादेशः नाम षष्ठीनिर्दिष्टस्य अन्त्यस्याल आदेशः स्यात् इति खलु वदामः। अतः तर्हि तृ इति यः आदेशो विहितः तस्मिन् आदेशे यः तावत् ऋवर्णः वर्तते सः ऋवर्णः इतसंज्ञकः वर्तते। नाम उपदेशे जनुनासिक इत् इत्यनेन सूत्रेण इतसंज्ञां लभते अथवा इतसंज्ञा तस्य भवति इति भावः। कथयति ऋ इति अविभक्तिको निर्देशः प्रक्रियासमये न दृश्यति। मूले ऋ इति कथमेवम् उपयुज्यते भवता? ऋ इत्यत्र पदसंस्कारः कश्चन कर्तव्यो वा न वा? एवं खलु? अतः नाम प्रक्रिया कथनवेलायाम् अविभक्तिकः निर्देशः प्रचलति भोः, क्लेशो नास्ति। तत्र अन्यथा न चिन्तनीयम्। अपदं न प्रयुञ्जीत इति महाभाष्यकारेण उक्तम् अस्ति। तत्र पदनिर्माणाय काचित् प्रक्रिया बोध्यमाना वर्तते। तस्मिन् सन्दर्भे अविभक्तिकः निर्देशः शब्दानां यः क्रियते सः न दुष्यति, क्लेशो नास्ति। अतः अविभक्तिकः निर्देशः ऋ इति यः कृतः, ऋ इति विभक्तिं विना यत् प्रयुक्तं तत् साधु एव इति। नाम साधुत्वं नाम स्पष्टतार्थम् अविभक्तिकः निर्देशः कृतः इति भावः। अथवा नपुंसकलिङ्गे प्रयोक्तव्यं। ऋणि ऋणि अजन्तनपुंसकलिङ्गप्रकरणे अस्माभिः तत्र धातृधातृणी धातॄणि इत्यादीनि रूपाणि दृष्टानि खलु। तद्वद्वा अत्र एषः नपुंसकलिङ्गे अवगन्तव्यः इति मया उच्यते, व्याख्यात्रा तु नोक्तं। ततः सम्भवति वा न वा इति भवन्तः अपि चिन्तयन्तु। अस्तु, अग्रे अलोन्त्यस्य इति नकारस्य तकारः एवं खलु। नाम मघवन् इति शब्दे यः नकारः अन्ते श्रूयमाणः वर्तते तस्य नकारस्य स्थाने तकारादेशो भवति। केन? अलोन्त्यस्य षष्ठीनिर्दिष्टस्य अन्त्यस्याल आदेशः स्यात् इति कथयामः खलु। तस्य अग्रे कथयति सर्वादेशस्तु न। नाम सर्वादेशस्तु न भवति। कुतः? नानुबन्धकृतमनेकाल्त्वम् इति वचनात्। जसः शी इति सूत्रपठनवेलायाम् इदं वचनं पठितमिति स्मरामि। परिभाषा एषा। नानुबन्धकृतम् अनेकाल्त्वं नाम अयम् एकाल् वर्तते अनेकाल् वर्तते इति निर्णयः अनुबन्धानां गणनां विधाय न कर्तव्या।
अनुबन्धविनिर्मुक्तस्य अनुबन्धो नाम इतसंज्ञकः अनुबन्धविनिर्मुक्तस्य एव एकाल्त्वं वा अनेकाल्त्वं वा अस्माभिः निश्चेतव्यम् इति भावः। एवं खलु अनुबन्धकृतम् अनेकाल्त्वं न इति। अतः सर्वादेशोऽपि न भवति। तृ इत्यत्र तु अनेकः अल् वर्तते, अतः अनेकाल्शित् सर्वस्य इत्यनेन अयं तृ इति आदेशः तृ इत्यस्यापि त इति आदेशः सर्वस्यापि मघवन् इति शब्दस्य स्थाने भवतु इति तु न मन्तव्यम्। यतोहि अयम् अनेकाल् नास्ति, अयं तु एकाल् अस्ति। अस्य तु त इत्यस्य एव अनुबन्धविनिर्मुक्तस्य एव परिगणनं क्रियते। एकाल्त्वात् षष्ठीनिर्दिष्टस्य अन्त्यस्य एव अलः आदेशः भवति। षष्ठी च मघवा इति षष्ठ्यर्थे विहितेन प्रथमान्तपदेन बोध्यते। षष्ठ्यर्थे सा तत्प्रथमान्तं वर्तते व्यत्ययेन इति मया उक्तमेव। व्यत्ययश्च नाम कः तद् अग्रे पठिष्यते। सद्यः बुद्धौ भवन्तः एवमेव स्थापयन्तु। कस्याञ्चित् विभक्तौ प्रयुक्तायां विभक्त्यन्तरस्य अर्थबोधः अथवा विभक्त्यन्तरस्य अर्थकथनं यद्भवति तद् व्यत्ययकारणात् भवति। व्यत्ययश्च बहुविधः भवति, तद् अनुपदमेव स्फुटीभविष्यति अग्रे शास्त्रे। समीचीनम्। तर्हि कथयति मघवत् स इति स्थिते। अपि च बुद्धौ इदमपि स्थापनीयं यद्वयं त्रादेशपक्षे रूपाणि साधयन्तः स्मः। अर्थात् एतेन मघवा बहुलम् इत्यनेन तृ इति आदेशः विकल्पेन खलु क्रियते। अतः तस्मिन् पक्षे अस्माभिः विमर्शः क्रियमाणः वर्तते इति भावः। कथ्यते मघवत् स इति स्थिते। लक्ष्यं किम् अस्ति? लक्ष्यम् अस्ति अस्माकं तत्र मघवान् इत्यस्य रूपस्य सिद्धि। मघवा इति रूपं साधनीयम् अस्ति, तदस्ति लक्ष्यम्। तत्र अग्रे पश्यन्तु, सर्वनामस्थाने इति वर्तते। मघवान् क्षन्तव्यः। मघवान् सत्यं। तृ इति आदेशपक्षे मघवान् इति रूपं साधनीयं वर्तते। तदभावपक्षे मघवा इति तु अग्रे साधयिष्यते। समीचीनम्। अस्तु। तर्हि मघवत् इति स्थिते अग्रिमं कार्यमत्र किञ्चन कर्तव्यं वर्तते। तदर्थं सूत्रारम्भः अत्र क्रियते। नाम तत्र नुमागमः कर्तव्यः वर्तते। तदर्थं सूत्रारम्भः क्रियते। सूत्रं वर्तते एवम्। उगितचां सर्वनामस्थाने धातोः अङ्गाधिकारस्थम् इदं सूत्रं भवति। सप्तमाध्यायस्य प्रथमपादस्य 70तमं सूत्रं भवति। तत्र उगितचाम् इति प्रथमं पदं भवति। तदिदं पदं प्रथमाविभक्तेः बहुवचनान्तं भवति। सम्यक्। सर्वनामस्थाने इति सप्तम्यन्तं पदं भवति। अदहातोः इति च तत्र षष्ठ्यन्तं पदं भवति। षष्ठीविभक्तेः एकवचनान्तं भवति। व्याख्याता कथयति अदहातोः इति छेदः। नाम एवं रीत्या पदच्छेदः अवगन्तव्यः। नाम तत्र पूर्वरूपं जातं वर्तते। सर्वनामस्थाने अधातोः एङः पदान्तादति इत्यनेन विग्रहं कृत्वा दर्शयति व्याख्याता। उक् इति येषान्ते उगितः।
अग्रे प्रथमं पदम् एतावदेव अस्ति वा न खलु प्रथमं पदं तु सूत्रस्य उगितचाम् इति वर्तते तर्हि कथं विग्रहः उक् इक येषां ते उगितः उगितश्च अच्छ उगिदचः इतरेतरयोगद्वन्द्वः भवति बहुव्रीहि गर्भ इतरेतरयोगद्वन्द्वः अत्र भवति इति भावः एवं खलु अतः उगिदचः तेषाम् उगिदचाम् न धातुः अधातुः तस्य अधातोः इत्येवं विग्रहः कर्तव्यः अच् इत्यनेन प्रकृते किं ग्राह्यम् इत्येतस्मिन् विषये कथयति तत्र व्याख्याता अत्र प्रथमतया रूपं मूले तु अग्रे मघवान् इति दत्तं वर्तते अस्तु क्रमशः गच्छामः स्पष्टता भविष्यति नाम त्रित्वाभावे मघवान् इति रूपं साधनीयं त्रित्वा नैव त्रित्वभावे नाम त्रित्वं नाम तृ इति आदेशः यस्मिन् पक्षे भवति तदा मघवान् तृ इति आदेशः यस्मिन् पक्षे न भवति तदा मघवा इति भेदः रूपभेदः अग्रे भविष्यति अस्तु आम् कथयति अग्रे व्याख्याता नाम अच् नाम कः अत्र इत्येतस्मिन् विषये स्पष्टतां करोति किम् एषः यः अच् वर्तते सः तत्र अच् प्रत्याहारो वा यत्र सर्वेपि स्वराः अन्तर्भवन्ति अथवा अन्यदेव किमपि इदं तदेव उच्यते अच् इति लुप्तनकारस्य अञ्चु गतिपूजनयोः इति धातोर्ग्रहणं यद्भोः अत्र अच् इति प्रत्याहारो नास्ति अत्र तु अञ्चु गतिपूजनयोः इति कश्चन धातुः भवति तस्य धातोः अत्र ग्रहणं वर्तते इति तत्रापि तस्य नकारस्य लोप कृतनकारलोपस्य धातोः अत्र ग्रहणं कृतं वर्तते इति नाम नकारः न श्रूयते इति अग्रे कथयति अधातोः इति उगिदुविशेषणं नाम सूत्रे अधातोः इति यत् पठितं वर्तते तद् उगित् इत्यस्य विशेषणं वर्तते न तु अञ्चतेः विशेषणं नास्ति नाम अञ्चु इति यः धातुः तत्र पठितः तस्य विशेषणं न भवति परन्तु उगित् इत्यस्य विशेषणं भवति सूत्रे नाम तद् व्याख्यानात् सर्वमपि असम्भवात् यतः अञ्च इति अधातुः कथं भवति भोः सः तु धातुरेव वर्तते आम् उगितः ये वर्तन्ते ते अधातवः भवितुम् अर्हन्ति तत्र क्लेशो नास्ति इति भावः सम्यक् इति तत्र उक्तं कथयति इदितोऽनुं धातोः इत्यतः नुमित्यनुवर्तते इदितोऽनुं धातोः इति सूत्रं तु अग्रे अस्माभिः पठिष्यते तस्मात् सूत्रात् प्रकृते नुम् इत्यस्य नुमः अनुवर्तनं भवति इति भावः तदाह नाम आहत्य सूत्रार्थं कथयति अधुना सर्वं विचार्य अतः व्याख्याता इङ्गितं करोति अधातोरुगित इत्यादिना मूले पश्यन्तु अधातोः उगितः नलोपिनः अञ्चतेश्च नाम अधातोः उगितः नाम यः उगित् अधातुः वर्तते तस्य नलोपिनः अञ्चतेश्च नाम तादृश अञ्चूगतिपूजनयोः इति धातुः यस्य नकारस्य लोपः जातः वर्तते उकारस्तु तत्र इतसंज्ञकः भवति एवं खलु नलोपिनः अञ्चतेश्च नाम अच् इत्यस्य च नुमागमः स्यात् नाम नुमागमः भवति स्यात् सर्वनामस्थाने परे तच्च सूत्रे एव वर्तते किं सर्वनामस्थाने तत्र निमित्तसप्तमी वर्तते सर्वनामस्थाने परे इति
इति सूत्रस्य अर्थः। व्याख्याता कथयति नुमि मकारः इत् नाम नुम् यः अत्र विहितः तत्र यः मकारः वर्तते सः तु इतसंज्ञकः वर्तते। उकारः उच्चारणार्थः, तत्र यः उकारः स तु उच्चारणार्थकः वर्तते। मित्वात् अन्त्यादचः परः, अतः अयं नुम् यस्य यस्य उक्तः अत्र, एकः तु उक्तः अधातोः उगितः, उगिति यः अधातुः तस्य, नलोपि च यः अञ्च धातुः अर्थात् अच् इति रूपेण यः अञ्चु इति धातुः यः श्रूयमाणः वर्तते तस्य च नुमागमः नाम मित्वात् अन्त्यस्य अच्त्वेन एषः भविष्यति। कदा सर्वनामस्थानसंज्ञकः परतः अपेक्षितः, तच्च वयं जानीमः सूडनपुंसकस्य अथवा श्रीसर्वनामस्थाने। उक्तवान् नुमि मकारः इति उकारः उच्चारणार्थः, मित्वात् अन्त्यात् अचः परः इति। अग्रे अजिति अच् प्रत्याहारो न गृह्यते, तदेव यत् पूर्वमुक्तं, नाम अच् इति प्रत्याहारो वा धातुर्वा, परन्तु धातुरस्ति इत्यत्र किं विनिगमकं, प्रत्याहारे एव उच्यताम्। न गृह्यते कुतः, व्याख्यानात्, व्याख्यानबलात् तथा कथयामः भोः, अतः न गृह्यते। परन्तु व्याख्याने अपि विनिगमकं किमपि भवति खलु। विनिगमकं नाम एकं तु लक्ष्यं भवति, अपरतः स्वयं सूत्रकारः एव, सूत्रकारस्य एव व्यवहारः तत्र ज्ञापकः भवति। कथयति व्याख्यानात्, कथयति नपुंसकस्य झलचः इत्यजग्रहणाच्च इति। नाम अत्र अच् प्रत्याहारः न गृह्यते, कुतः, नपुंसकस्य जलचः इत्यस्मिन् सूत्रे अचग्रहणेन तद् ज्ञाप्यते। तत्र अचग्रहणेन स्वराः गृहीताः वर्तन्ते। यदि स्वराः एव अच् प्रत्याहारः अर्थात् स्वराः एव विवक्षिताः स्युः अत्रापि, तर्हि तु ततः एव अनुवर्तनं भवितुमर्हति खलु। किमर्थं पुनः अचग्रहणं कर्तव्यं, तदेव कथयति। अन्यथा उगिदजाम् इत्येव सिद्धे तद्वैयर्थ्यात्, अथवा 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 नाम तदेव उगिदजां सर्वनामस्थाने इत्यत्र यः अच् वर्तते, एतेनैव अजन्तात् सर्वनाम नाम अजन्तस्य सर्वनामस्थाने परतः नुमागमः विधास्यते। तर्हि नपुंसकस्य झलचः इत्यस्मिन् सूत्रे अचग्रहणस्य अपेक्षा एव नास्ति, तत्र व्यर्थं खलु। नपुंसकस्य झलः तावदेव तत्र वक्तव्यं खलु। अतः तस्य वैयर्थ्यं स्यात्। अतः एतावत् महद्वचनं तु व्यर्थं न भवति। तर्हि नूनमेव अत्र अच् अर्थात् नाम उगिदजां सर्वनामस्थाने इत्यत्र उगिदजाम् इत्यत्र अच् इति अर्थात् नैष प्रत्याहारः, अपि तु एषः अञ्चु गतिपूजनयोः इत्यस्य लुप्तनकारस्य अच् इति धातोः ग्रहणम् इति भावः। तस्य धातोः अच् रूपेण ग्रहणं नाम लुप्तनकारस्य अञ्चु इति धातोः ग्रहणम् अच् रूपेण इति भावः। इतोपि प्रमाणयति वृद्धिः गुणः इत्यादि निर्देशाच्च, एवं खलु। यदि प्रकृते अच् इत्यनेन स्वरः एव गृहीतः स्यात्, तर्हि अजन्तात् नाम अजन्तस्य नुमागमः भवति कदा, सर्वनामस्थानसंज्ञके परतः इत्यपि एकः अर्थः लभ्यते खलु अत्र। तथा चेत् वृद्धिरादै च आरम्भे उच्यते, तत्र पदं किं प्रयुज्यते, वृद्धिः। अदेङ्गुणः, तत्र पदं किं प्रयुज्यते, एकं गुणः इत्यादि निर्देशाच्च। अर्थात् कः भावः अत्र तदवगच्छन्तु। यदि अजन्तात् परतः अजन्तात् सर्वनामस्थाने परतः अजन्तस्य नुमागमः भवति इति यदि विवक्षितं स्यात्, तर्हि वृद्धिः इत्यत्र अपि नुमागमः सूत्रकारेण क्रियेत वा न वा। अजन्तः कः तत्र, वृद्धि इति शब्दः, इकारः अन्ते अस्ति, स च अच्। परतः सर्वनामस्थानसंज्ञकः प्रत्ययः कः, सु। ततः वृद्धि इत्यस्य नुमागमे सति वृद्धि न सु हल्ङ्यादिना सोर्लोपः भवति स्म, वृद्धिन्।
पुनः कदाचित् न लोपः प्रातिपदिकान्तस्य इति कृत्वा वृद्धिः इत्येव अवशिष्यते स्म, अनिष्टता भवति स्म। परन्तु तथा प्रयुक्तं वा न खलु? तत्र नुम् दृश्यते वा न खलु? नुम् रहितः एव प्रयोगः दृश्यते वा? एवं खलु? वृद्धिः इत्येव खलु श्रूयते। अतः अत्र अयम् अच् अच् प्रत्याहारः न इति सूत्रकारस्य वचनमेव प्रमाणं भवति। एवमेव गुणः। गुणः इत्यत्र अपि तथैव अन्ते अच् अस्ति, अकारः गुण अणकारात् परतः अ इति, तस्मात् परतः तत्र नुम् दृश्यते वा न खलु? तर्हि तेनैव ज्ञायते यत् प्रकृते एतेन अच् इत्यनेन अच् प्रत्याहारः न गृह्यते। न च अत्र एवं वक्तव्यं यद् नपुंसकस्य झलचः इत्यनेन तत्र कुतः ननुम् इति चेत् वृद्धिशब्दः गुणशब्दः नपुंसकलिङ्गे नास्ति, अतः ननुम् अजन्तत्वे सत्यपि ननुम्। समीचीनं। तर्हि एतावन्तः निर्देशाः प्रमाणानि युक्तयः प्रदर्शिताः। अधुना तु अङ्गीकरोतु भोः यद् अत्र अच् इति प्रत्याहारः नास्ति, स्वराः न सन्ति। अयम् अञ्चु इति धातोः तत्र लुप्तनकारस्य ग्रहणं कृतं वर्तते अच् इति रूपेण। तच्च उदाहरणेषु अपि अग्रे अनुपदमेव स्फुटीभविष्यति। एवं किल? अग्रे कथयति अधातोः इत्येतत्तु अग्रे गोमच्छब्दनिरूपणावसरे गोमत् इति शब्दः अग्रे निरूपयिष्यते। मूले एव व्याख्यास्यते। नाम अधातोः इति कुतः उक्तं? नाम उयितः, नाम अधातुर्भूतः यः उगित् तस्मात् तत्तत्रैव व्याख्यास्यामः। तद् कुतः उक्तमिति गोमच्छब्दनिरूपणावसरे वक्ष्यते। तकारान्तशब्दाः यदा व्याख्यास्यन्ते तदैव तत्र वक्ष्यते। तत्प्रयोजनं च तत्रैव वक्ष्यते। तस्य प्रयोजनं नाम अधातोः इति किमर्थमुक्तं तस्य प्रयोजनमपि वयं तत्रैव कथयिष्यामः इति भावः। अतः तावत्पर्यन्तं वयमपि प्रतीक्षामहे। समीचीनम्। तर्हि एतावता स्थितिः का आसीत्? मघवत् स इति खलु स्थितिः आसीत्। अतः मूले कथयति व्याख्याता च इङ्गितं करोति उपधादीर्घ इति। मूले उक्तं खलु उपधादीर्घः इति। मघवन्त स तदेव मघवत् इत्यत्र अन्त्यः अचकः वकारात् परतः विद्यमानः अकारः तस्य मिदजोन्त्यात् परः इति परिभाषाबलात् नुम् आगत्य, नाम तस्मात् परतः आगत्य नुम् तिष्ठति। एवं खलु? तर्हि प्रकृते कं धर्ममाश्रित्य अयं नुम् प्रवृत्तः? नाम सूत्रे अधातोः उगितः नलोपिनः च, अधातोः उगितः नलोपिनः अञ्चतेश्च, तदर्थं मघवत् इति शब्दस्य रूपसिद्धिः द्रष्टव्या। एवं खलु? तत्र पश्यन्तु, विषयत्रयम् अस्माभिः दृष्टं किल? औणादिकसूत्रेण एते निपात्यन्ते। परन्तु तस्य उगितत्वं कदा सम्पन्नम् इति चेत् यदा मघवन् इति शब्दस्य तृ इति आदेशः कृतः। मघवन् इति तु उणादिनिष्पन्नं मूलरूपं नकारान्तं, तस्य यदा तृ इति आदेशः कृतः तदा खलु मघवत् इति रूपं सिद्धम्। तृ इति आदेशात् परमेव च अस्य उगिदन्तत्वम् अपि लब्धं वा न वा? यथा तृ इति यः वर्तते सः
तत्र उक् प्रत्याहारे अन्तर्भवति वा न वा? अतः उक् प्रत्याहारे अन्तर्भावकारणात् प्रकृते नुमागमः भवति इति भावः। अत एव मघवनतस् इति स्थितिः लब्धा। तदेव सूत्रार्थः पठितः उत्तमः विषयः, परन्तु सूत्रार्थे कं धर्मम् आदाय कं पक्षम् आदाय यत्र बहवः पक्षाः उक्ताः वर्तन्ते, यतः तत्र न लोपिनः अञ्चतेः अपि नुम् उक्तः वर्तते, पुनः अधातोः उगितः अपि नुम् उक्तः वर्तते। अच् धातोः तु प्रसङ्गः एव नास्ति अत्र, अञ्च धातोः तु प्रसङ्गः एव नास्ति अत्र। अतः तत्र नकारः एव क्षन्तव्यः। मघवत् शब्दः तत्र उगिदन्तः वर्तते, अतः स एव ग्राह्यः। ऋ उक् प्रत्याहारे अन्तर्भवति इति कृत्वा अस्तु। तर्हि मघवनत इति स्थिते कथयति हल्ङ्यादिना सुलोपे सु इत्यस्य स यः वर्तते, हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इत्यनेन सूत्रेण सोर्लोपः भवति। संयोगान्तलोपे च सति सोर्लोपः जातः, तर्हि का स्थितिः लब्धा? मघवन्त तकारस्य संयोगान्तस्य लोपः इत्यनेन तकारस्य लोपः भवति। सर्वनामस्थाने च सम्बुद्धौ इति दीर्घ इत्यर्थः। सर्वनामस्थाने च सम्बुद्धौ इति सूत्रं पूर्वं पठितं वर्तते। तेन मघवन् इत्यत्र तत्र वकारोत्तरवर्तीयः अकारः वर्तते, तस्य दीर्घो भवति, अतः मघवान् इति सिद्ध्यति। एवं खलु? अग्रे कथयति नन्विह दीर्घे कर्तव्ये, नाम अत्र दीर्घे कर्तव्ये संयोगान्तलोपस्य असिद्धत्वात्। एवं खलु? अवधानेन एषः पक्षः श्रोतव्यः। दीर्घः कृतः केन कृतः? सर्वनामस्थाने च सम्बुद्धौ इत्यनेन कृतः। एवं किल? संयोगान्तलोपस्य असिद्धत्वात्, नाम संयोगान्तलोपः असिद्धः तत्र वर्तते। एवं खलु? नान्तत्वाभावात्, नाम नकारान्तत्वं न लभ्यते, यतोहि सर्वनामस्थाने च सम्बुद्धौ इति यद्वर्तते तस्य कृते तत्र नान्तत्वं खलु अपेक्षितम् इत्येव किल पठितम्। नान्तस्य उपधायाः दीर्घः स्यात् असम्बुद्धौ सर्वनामस्थाने सौपरे, असम्बुद्धौ सर्वनामस्थाने परतः, सौपरे एव इति न। अपि च सपादसप्ताध्यायी अस्ति एषा। अतः कथयति तत्र सपादसप्ताध्याय्याः दृष्टौ त्रिपादी असिद्धः। एवं किल? संयोगान्तस्य लोपः इति च त्रिपादी वर्तते, तदेव कथयन्नस्ति। नाम ननु इह दीर्घे कर्तव्ये संयोगान्तलोपस्य असिद्धत्वात् नान्तत्वाभावात्, नाम संयोगान्तलोपः तु असिद्धः, अतः नकारान्तत्वं न लभ्यते। मघवन् संयोगान्तलोपस्य इत्यनेन कस्य लोपः कृतः? तकारस्य लोपः कृतः। तर्हि तकारलोपं न पश्यति कः? सर्वनामस्थाने च सम्बुद्धौ। कुतः? तद्दृष्टौ संयोगान्तस्य लोपः इति असिद्धः खलु। तर्हि तकारलोपं न पश्यति, तर्हि नकारान्तत्वम् अधुना अस्य नास्ति। मघवन् शब्दस्य अस्य तु तकारान्तत्वं वर्तते सर्वनामस्थाने च सम्बुद्धौ इत्यस्य दृष्टौ। कथयति पचन् इत्यादाविव दीर्घो न सम्भवति। पचन् इति यथा प्रयोगः भवति शत्रुप्रत्ययान्तः, तत्र पचन् वस्तुतः शत्रुप्रत्ययान्तशब्दः भवति पचत्। शप्शनोर्नित्यम् इत्यनेन नुमागमः भवति। पचनत्
संयोगान्तस्य लोपः इत्यनेन तकारस्य लोपः भवति। सु अपि आगच्छति तत्र, तस्यापि अनया रीत्यैव लोपः, हल्ङ्यादिनलोपः। तकारस्य लोपः भवति, परन्तु ततः सर्वनामस्थाने च असम्बुद्धौ इत्यनेन तत्र दीर्घो न भवति। अन्यथा पचान् इति रूपं भवति स्म। तर्हि अहं पचन्नस्मि इति वक्तव्ये अहं पचान् अस्मि इति अनिष्टं प्रसरति स्म, परन्तु तत्र तदेव असिद्धत्वादेव उपधादीर्घः वार्यते। तर्हि यथा तत्र तथा अत्रापि खलु उपधादीर्घः निवारणं स्यात्। तथा चेत् मघवान् इति रूपं तु न स्यादेव, मघवन् इत्येव स्यात् प्रथमाविभक्तेः एकवचने। एवं खलु पचन् इत्यादाविव दीर्घो न सम्भवति, नाम दीर्घः न सम्भवति अत्र इत्यत आह। तर्हि किं मघवान् इति रूपं तु अपेक्षितमेव खलु। तर्हि कः उपायः आश्रयणीयः येन अस्य रूपस्य सिद्धिः स्यात् इत्यत आह। किमाह? दीर्घे कर्तव्य इति मूले पश्यन्तु समाधानम्। दीर्घे कर्तव्ये संयोगान्तलोपस्य असिद्धत्वं न भवति। कुतः? बहुलग्रहणात्। एवं खलु। नाम प्रकृते दीर्घे कर्तव्ये, नाम दीर्घः यदा कर्तव्यः वर्तते सर्वनामस्थाने च असम्बुद्धौ इत्यनेन नान्तस्य उपधायाः दीर्घः यदा कर्तव्यः वर्तते तदा मघवा बहुलम् इत्यत्र बहुलग्रहणसामर्थ्यात्, यद्यपि तेन दीर्घः न क्रियमाणः वर्तते, तेन तु तृ इति आदेशः मघवन् शब्दस्य क्रियमाणः वर्तते, तथापि तत्र बहुलग्रहणसामर्थ्यात्, नाम तत्र विद्यमानं बहुलग्रहणसामर्थ्यात् अत्रापि कार्यं कार्यते। एवं खलु। नाम विकल्पः एव तृ इति आदेशस्य कृते अपेक्षितः यदि, तर्हि बहुलम् एतावद् दीर्घं वचनं किमर्थं करोति भोः सूत्रकारः? निश्चयेन तस्य विभाषा इत्यपेक्षया अन्यानि अपि कार्याणि कानिचन अत्र मघवच्छब्दविषये अपेक्षितानि वर्तन्ते, तानि च बहुलग्रहणसामर्थ्यात् साधयन्तु इति कृत्वा बहुलम् इति उक्तवान्। परन्तु किमिदं बहुलं? तत् खलु ज्ञातव्यम्। अतः तत्र कथयति व्याख्याता, एका कारिका वर्तते व्याकरणजगति प्रसिद्धा कारिका एषा। क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः क्वचिद्विभाषा क्वचिदन्यदेव। एते चत्वारः अर्थाः भवन्ति बहुलस्य। क्वचित् प्रवृत्तिः नाम सूत्रस्य प्रवृत्तिः क्वचित् भवति, क्वचित् सत्सु निमित्तेषु अपि अप्रवृत्तिः भवति, क्वचित् अप्रवृत्तिः इति भावः। क्वचित् विभाषा, क्वचित् विकल्पः नोक्तः न च अनुवृत्त्या लब्धः, तथापि विकल्पं भवति, विकल्पः भवति। क्वचिदन्यदेव, क्वचित् सूत्रस्य प्रवृत्तिरपि नास्ति, सूत्रस्य अप्रवृत्तिरपि नास्ति, क्वचित् नाम तत्र विकल्पोऽपि नास्ति, किमपि अन्यदेव यत् सूत्रेण सुतरां कर्तुं न शक्यते, तादृशमपि कार्यते कदाचित्। क्षेत्रान्तरे प्रविश्यापि किमपि कदाचित् कार्यते। यथा मघवा बहुलम् इत्यत्र विद्यमानं बहुलं मघवच्छब्दविषये सर्वनामस्थाने च असम्बुद्धौ इत्यनेन संयोगान्तस्य लोपः इत्यस्य असिद्धत्वे सत्यपि बहुलं दीर्घम् उपधादीर्घं कारयति इति भावः। समीचीनम्। ततः अग्रे कथयति, अत्र इति प्रथमायाः पङ्क्तेः मया तत्र व्याख्यानं कृतं, नाम सरलार्थः उक्तः। कथम् एवं? तर्हि क्व किं कार्यं? नाम चतुर्विधं बहुलम् इत्युच्यते, तर्हि तस्मिन् चतुर्विधे बहुले किं बहुलत्वं क्व प्रयोक्तव्यम् इति चेत् तद्वितीयायां पङ्क्तौ उच्यते। शिष्टप्रयोगाननुसृत्य लोके विज्ञेयमे तद्बहुलग्रहेतु इति। शिष्टैः कृताः ये प्रयोगाः सन्ति तान् अनुसृत्य
तैः कृतेषु प्रयोगेषु तत्तद्विधेः आवश्यकताञ्च अनुसृत्य बहुलस्य अस्माभिः ग्रहणं कर्तव्यं। लोके विज्ञेयमेतद् बहुलग्रहेतु, नाम बहुलग्रहणमत्र कर्तव्यं, बहुलस्य अयमर्थः अत्र उपनिवेशनीयः इत्यादिकं तु एवं रीत्या अस्माभिः विज्ञेयं भवति इति भावः इति स्थितिः। समीचीनम्। अग्रे कथयति। अत्र दीर्घे कर्तव्ये, अत्र नाम मघवन तस इत्यत्र सकारलोपे तकारलोपे च दीर्घे कर्तव्ये। संयोगान्तलोपस्य न असिद्धत्वम्, अर्थात् सिद्धत्वमेव। सपादसप्ताध्यायी त्रिपादिं न जानाति चेदपि प्रकृते दीर्घप्रसङ्गे जानाति। सपादसप्ताध्यायी त्रिपादिं जानाति, नाम सर्वनामस्थाने च सम्बुद्धौ इति त्रिपाद्यां विद्यमानं सूत्रं संयोगान्तस्य लोपं जानाति। अतः तकारलोपः तद्दृष्टो अस्ति, नान्तत्वं लभ्यते। नान्तत्वं लभ्यते चेत् उपधादीर्घः सम्भवति इति भावः। अग्रे पचन्नित्यादौ तु असिद्धत्वम् एव इति बहुलग्रहणान् लभ्यते इत्यर्थः। पचन्नित्यादौ तु असिद्धत्वमेव भवति, तत्र तु एवं सिद्धत्वं न भवति। सोऽपि अर्थः प्रकृते बहुलग्रहणादेव लभ्यते। नाम तदेव क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः, क्वचित् असिद्धत्वस्य प्रवृत्तिः क्वचित् असिद्धत्वस्य न प्रवृत्तिः इति बहुलग्रहणात् लभ्यते। प्रकृते च बहुलसम्बन्धः अस्ति एव मघवा बहुलम् इति कारणात्। समीचीनम् इति कश्चन विशेषः अत्र उच्यते। इदानीम् एतावद् अवगतं चेत्, नाम मघवान् इति रूपं साधितं सम्यक्तया, तर्हि तत्र अग्रे यः पूर्वपक्षः तस्य समाधानाय अस्माभिः यत्नः कर्तव्यः वर्तते। सम्यक् कथयति। ननु त्रादेशपक्षे मघवन्नित्येवास्तु बहुलग्रहणेन संयोगान्तलोपस्य असिद्धत्वाभावकल्पनायां प्रमाणाभावात्। किमर्थं मघवान् इति साधनीयं भोः? यथा पचन्नस्ति तद्वत् मघवन् इत्येव वदतु। अत्र भवता बहुलग्रहणम् आदाय संयोगान्तलोपस्य असिद्धत्वं कल्पितं, संयोगान्तलोपस्य असिद्धत्वस्य अभावः कल्पितः, ततः उगितां सर्वनामस्थाने इत्यनेन उपधादीर्घः अत्र कारितः इत्येतादृशकल्पनायां किमपि प्रमाणमस्ति वा? मया तु प्रमाणं न दृश्यते इति पूर्वपक्षी कथयति। अतः किमर्थं मघवान् इति साधयितुं भवान् एतावत् शीर्षासनं कुर्वन्नस्ति? मघवान् त्यजतु, मघवान् इति रूपं त्यजतु, मघवन् इति रूपमेव स्वीकरोतु प्रथमाविभक्तेः एकवचने अपि। एवं खलु कथयति। वेदे तु यज्ञेन मघवान् इत्यादौ, नाम वेदे प्रयोगः दृश्यते मघवान् इति, वेदे खलु दृश्यते। तत्र तु नाम वेदे तु यज्ञेन मघवान् इत्यादौ दीर्घः छान्दसः भविष्यति। एवं खलु सर्वे विधेयश्छन्दसि विकल्प्यन्ते अथवा बहुलं प्रवर्तन्ते। एवं खलु दीर्घः छान्दसः भविष्यति, नाम छान्दसत्वात् अथवा छन्दस्त्वात् तस्य दीर्घस्य साधुत्वं वा अथवा सः वेदप्रयोगत्वात् आर्षप्रयोगत्वात् तत्र दीर्घः मन्तव्यः। तत्र सिद्धत्वम् असिद्धत्वम् अथवा पाणिनीयशास्त्रपरिकल्पनं तत्सर्वं किमपि कार्यं न करोति।
एवं खलु। अथ वेदे दीर्घः श्रूयमाणः वर्तते, तस्य तु छान्दसत्वात् दीर्घः उच्यतां। लोके भवान् मघवान् इति रूपं साधयन् अस्ति, तत्रापि एतावत् तत्र असिद्धत्वस्य अभावम् उक्त्वा सर्वं बहुलग्रहणं कृत्वा इत्यत्र प्रमाणं नास्ति खलु इति पूर्वपक्षिणा आक्षिप्यमाणं वर्तते। इत्यतः आह किमाह तथा चेति मूले पश्यन्तु। तथा च श्वन्नुक्षन् इति ओणादिसूत्रस्य संख्या अपि दीयमाना अस्ति मूले। 57 सूत्रम् ओणादिषु पठिष्यते अस्माभिः अग्रे। एवं किल श्वन्नुक्षन् तदेव सूत्रं यद् व्याख्यायां पूर्वम् आरब्धमासीत्। श्वन्नुक्षन् पूषन् प्लीहन् इत्यादि। कथयति मूले पश्यन्तु। इति निपातनात् व्याख्यात आदौ कथयति किं त्रादेशपक्षे संयोगान्तलोपस्य असिद्धत्वाभावम् उपगम्य एव इति अर्थः। नाम त्रादेशपक्षे संयोगान्तलोपस्य असिद्धत्वस्य अभावः भवति, नाम असिद्धत्वं न भवति, संयोगान्तस्य लोपः इति दृष्टौ। इति अभ्युपगम्य एव इत्यर्थः। तत्सूत्रं दृष्ट्वैव कथयति इति निपातनात्। निपातनादिति मूले पश्यन्तु। इति निपातनात् मघशब्दात् मतुपा च। नाम मघशब्दात् मतुप्रत्ययः। कथयति अग्रे मूले व्याख्यानं पश्यन्तु। कनिप्रत्ययस्य अवुगागमस्य घत्वस्य इति त्रयाणां निपातनादित्यर्थः। क्व तत्र उच्यते खलु निपात्यते खलु। श्वन्नुक्षन् इति निपातनात् इति एकः विषयः। अपरः मघशब्दात् मतुपा च। तथा च कथयति नान्तो मघवच्छब्दः, नाम नकारान्तः मघवच्छब्दः सिद्ध्यति इति भावः। नाम तत्र औणादिककन् प्रत्ययद्वारा मघवन् इति शब्दः सिद्ध्यति इति भावः। अग्रे किमुक्तं मूले मघशब्दात् मतुपा च तद्विषये कथयति व्याख्याता। मघशब्दादिति नाम धनपर्यायादित्यर्थः। मतुपा च नाम मतुप्रत्ययं विधाय मघः धनम् अस्य अस्ति इति अर्थे मतुपि नाम मतुपि परतः मादुपधायाश्च मतोर्वोयवादिभ्यः इति वत्वे नाम मघ मत् मतुपः मत् अवशिष्यते, तदस्यास्त्यस्मिन् इति मतुः इत्यस्मिन् अर्थे भवति। मघ मत् मकारस्य वकारादेशः मघवत् इति वत्वे तान्तः मघवत् शब्दः सिद्धः इति भावः। नाम तकारान्तः मघवत् शब्दः तत्रापि सिद्धो भवति इति भावः। भाषायामपि इति मूले कथयति पश्यन्तु। भाषायामपि नाम लोके छन्दसि च इत्यर्थः। नाम उभयत्र अयं शब्दः प्रयुज्यते, छन्दसि एव इति नास्ति भोः। भाषायामपि शब्दद्वयसिद्धिम् आश्रित्य एतत् सूत्रं प्रत्याख्यातम् आकरे। शब्दद्वये इति व्याख्याता कथयति मघवन् शब्दः मघवत् शब्दः। मघवन् शब्दः औणादिक प्रत्ययान्तः, मघवत् शब्दः मतु प्रत्ययान्तः। इति शब्दद्वयं मघवा बहुलम् इत्यस्य फलम्। एवं खलु मघवा बहुलम् इत्यनेन इति उक्त्वा बहुलमिति ग्रहणं कृत्वा लोकेऽपि शब्दः साधनीयः वर्तते, वेदे अपि साधनीयः वर्तते। एतदर्थं खलु मघवा बहुलमिति आरभ्यते। तस्य सिद्धिम् आश्रित्य इत्यर्थः। नाम शब्दद्वयसिद्धिम् आश्रित्य, नाम प्रकारान्तरेणापि अत्र सिद्धिः भवितुमर्हति। प्रत्याख्यातम् आकरे। नाम आकरे नाम तद् भाष्यादिषु भाष्यग्रन्थे अथवा भाष्यव्याख्यानग्रन्थे आकरे इति कथयति। केशाद्वोन्यतरस्यामिति सूत्रे कैयटग्रन्थे इत्यर्थः। नाम कैयटेन कैयटाचार्येण इदं सूत्रमेव अनपेक्षितमित्युक्तं वर्तते तत्र। तत्र किमुक्तं तद् वयम् अग्रिमे पाठे द्रक्ष्यामः। एतावान् विषयः यः अद्य विचारितः तं वयं सम्यक्तया बुद्धौ हृदये च अवधारयामः, येन अग्रे आगमिष्यमाणाः विचाराः अत्र स्फुटतां गच्छेयुः। एवञ्च अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुंलिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र त्रयोविंशः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।